हरे कृष्ण। श्रीमद् भगवद गीता द्वितीय अध्याय अथ सांख्ययोग। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलैक्षणं विषीदन्तम् इदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतः तः कश्मलम् इदं भीषमे समुपस्थितम् अनार्यजुष्टम् अस्वर्गम् अकृतिकरमर्जुन क्लैब्यमस्माकमः पार्थ न एतत्त्वायुपपद्यते घोत्रं हृदय दौर्बल्यं त्यक्त्वा उत्तिष्ठ परन्तुप। अर्जुन उवाच कथं भीष्मम् अहं साङ्ख्ये द्रोणं च मधुसूदन ईशु विहृति यच्छामि पूजाहौ आदिसूदन गुरून् अहत्वा हि महानुभावान् श्रेया भक्तुं वक्ष्याम् अपि ह लोके हत्वार्थकामान् तु गुरुणा इह एव भुञ्जीय भोगान् रुधिर प्रदिग्धान न च एतत् विद्मः कतरत् न गरीय यद् वजायेम यदि वा न जायेयुः यानेव हत्वा न जीविविषम् ते अवस्थिताः प्रमुखे धर्तराष्ट्राः कापन्नदोष उपहत स्वभावाः पृच्छामि त्वं धर्मसम्मूढचेताः यत् श्रेयोः निश्चितं ब्रूहि तन्मे शिष्यते अहं शाधिमां त्वं प्रपन्न न हि प्रपश्यामि मम अपनुद्वात् यत् शोकमिच्छूषणम् इन्द्रियाणम् अवाप्य भूमौ अशोपतनं वृन्दम् राज्यं शूरनम् अपि च अधिपत्यम्। संजय उवाच एवं उक्त्वा ऋषिकेशं गूढकेशः परन्तुपः नाश्यैति गोविन्दम् उक्त्वा तूष्णीं बभूवुः। तम् उवाच ऋषिकेशः प्रहसन् इव भारत सेनयोर्वयोः मध्ये विषीदन्तम् इदं वचः। श्रीभगवानुवाच अशोचन् अम्ब शोच त्वं वादान् च भाषसे गत आशु न अगत आशु न च न अनुशोचन्ति पंडिताः न तु एव अहं जातु न असं न त्वं न इमे जनाधिपः न च एव न भविष्यामः सर्वे वयमतः परं देहि न अस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरं वाप्ति धीर तत्र न मोहति मातावता तु कौन्तेय शीत उष्ण सुख दुःखदाः आगम अपानीय अनित्या तान्ति तिक्षसवारतां यं हि न व्यथयन्ति एते पुरुषं पुरुषर्व शं दुःखं सुखं धीरम् अमृतत्वाय कल्पते न असद् विद्यते भावः न अभावः विद्यते सतः उभय अपि दृष्ट्वा अन्तः तु अयनो तत्त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वम् इदं ततं विनाशमव्ययस्य यस्य न कश्चित् कर्तुम् अर्हति अन्तवन्त इमे देहा नित्यस्य उक्ताः शरीरिणः अनाशिन अप्रेयस्मस्य तस्मात् युद्ध स्वभारत य एनं वेत्ति हन्तारं ये च एनं मन्यते हतम् उभयौ तौ न विजनित न अयं हन्ति न हन्यते न जायते त्रियते वा कदाचिन् न अयं भूत्वा भविता वा न भूयः अजो नित्यः श्वासतायं पुराण न हन्यते हन्यमाने शरीरे वेद अविनाशी नित्यं य एनम् अजमव्ययम् कथं स पुरुषः पार्थ कं घटयति हस्तिकं वंशासि जीर्णानि यथा विहाय
नवानि गृह्णाति नरः पराणि तथा शरीराणि विहाय जीर्णान् अन्यानि संयाति नवानि देहि न एनं छिदन्ति शस्त्राणि न एनं दहति पावकः न च एनं क्लेदन्ति अपानशोषति मारुतः अच्छेद अयम् औदाः अयम् अक्लेद अशोष्य एव च नित्यः सर्वगतः स्थाणु अचल अयं सनातनः अव्यक्त अयम् अचिन्त्य अयम् अविकार्य अयमुच्यते तस्मात् एवं विदित्वा न एनं न अनुशोचितुम् अर्हसि अथो च एनं नित्यजातं नित्यं वा मानसे मृतं तथापि त्वं महाबाहो न एनं शोचितुम् अर्हसि जातस्य हि ध्रुवं मृत्यु ध्रुवं जन्म मृत्युश्च च तस्मात् अपरिहार्ये अर्थे न तं शोचितुम् अर्हसि अव्यक्तदीनि भूतानि व्यक्त मध्यानि भारत अव्यक्तनिधनानि एव तत्र का परिवेदना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथा एव अन्यः आश्चर्यवत् च एनमन्यः शृणोति श्रुत्वापि एनं वेदं च एव कश्चित् देहि नित्यम् अवेद्य अयं देहे भारत तस्मात् सर्वाणि भूतानि न तं शोचितुम् अर्हसि स्वधर्मम् अपि च अवक्षे न विकम्पितुम् अर्हसि धर्मात् हि युद्धात् श्रेयः अन्यत् क्षत्रियस्य न विद्यते यदृच्छया च उपपन्नं स्वर्गद्वारम् अपवृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमे ईदृशम् अथोच्चत्वम् इमं धर्मं सङ्ग्रामं न करिष्यसि ततः स्वधर्मकृतिं च हित्वा पापं न अकीर्तिं चापि भूतानि कथयिष्यन्ति ते अव्ययं सम्भवितस्य च अकृते मरणात् अतिरिच्यते भयात्रणात् उपरतं मांसन्ते त्वं महारथा येषां च त्वं बहुमत बुद्ध्वा यास्यसि लाघवम् अवाच्यवादं च बहून् बोधिसन्ति तव हिताः निन्दन्त तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्राप्स्यसि स्वर्गं जित्वा वा वक्ष्यसे महीम् तस्मात् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्युश्च न एवं पापम् अवाप्स्यसि एषा ते अविहिता साङ्ख्ये बुद्धियोगे तु इमं शृणु बुद्धायुज्यो यया पार्थ कर्मबन्धं प्रहास्यसि न इह अविक्रन्तनाश अस्ति प्रत्यवं विद्यते स्वल्पम् अपि अस्य धर्मस्य त्रायते मतः भयात् व्यवसायातिका बुद्धिः एका इह कुरु नन्दन बहुशाखा हि अनन्ता च बुद्धय अव्यवसायिनम् याम् इमं पुष्पितं वाचं प्रबोधन्ति अविपुष्पितं वेदवादरताः पार्थ न अन्यत् अस्ति इति वादिनः कामात्मानः सर्गपरा जन्मकर्मफलप्रदं क्रियाविशेषबहुलम् आश्चर्यगतिं पथि भोग आश्चर्यप्रसक्तानां तया उपहतचेतसं व्यवसायतिग्मनिश्चयतिग्म बुद्धिः समाधौ न विधीयते त्रैगुण्यविजया वेदा निस्तर्यगुणभाव अर्जुन निदग्धनित्यसत्तस्थ निर्योगस्खेमो आत्मवान् यावन् अर्थ उपपाने सर्वतः संप्लुतोदके तवान् सर्वेषु देवेषु ब्रह्मणस्य विजानहत कर्मण्येवाधिकारते मा फलेषु कदाचन कर्मफलो हेतुर्मा ते सङ्गः अकर्मणि योगस्थ कुरु कर्मणि सङ्गः त्यक्त्वा धनञ्जय सिद्धि असिद्ध्यश्च समभूत्वा समत्वं योग उच्यते दूरेण हि अवरं कर्म बुद्धियोगात् धनञ्जय बुद्धशरणम् अकिञ्चित् अकृपाः फलं ते तव
बुद्धियुक्तजहाति एव उभः सुकृते दुष्कृते तस्मात् योगाय युजुष्य योगः कर्मसु कौशलं कर्मजं बुद्धियुक्त्वा हि फलं त्यक्त्वा मनीषिणं जन्मबन्धविनिमुक्ताः पदं गच्छन्ति मानामयं यदा ते मोहः कलिलं बुद्धिव्यतितरिष्यसि तदा गतांसि निवेदं श्रुतवेव श्रुतस्य च श्रुतिविप्रतिपन्नते यदा सा सती निश्चला समाधो अचला बुद्धि तदा योगम् अवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिशम्य केशव स्थितधि किमप्रभाषेत् किम् आसीत् व्रजेत किं श्रीभगवानुवाच प्रजयाति यदा कामन् सन्वर्तमनोगतन् आत्मनि एवात्मनो तुष्टः स्थितप्रज्ञ तदा उच्यते दुःखेषु अनुद्विग्नमनः सुखेषु विगतपृष्ठः वीतरागभयक्रोधः स्थितधीमुनि उच्यते या सर्वत्र अनभिस्नेय तत्तत्प्राप्य अशुभं न अभिनन्दित न दृष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते च अयं कुर्माङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रस अपि अस्य परं दृष्ट्वा निवर्तते यतत हि अपि कन्तेय पुरुषस्य विपस्थितः इन्द्रियाणि प्रमादीनि हरन्ति प्रशम्भं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्य इन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता यद्विजयन् पुंसः सङ्गतेषुपजायते सङ्गस्सञ्जायते कामः कामात् क्रोध अभिजायते क्रोधात् भवति संमोहः संमोहात् स्मृतिविभ्रमः स्मृतिभ्रंशः बुद्धिनाशः बुद्धिनाशात् प्रणश्यति रागदेशो विमुक्तै तु बीजयानीन्द्रियैश्चरन् आत्मवशविधेयात्मा प्रसादम् अधिगच्छति प्रसादे सर्वदुःखानां हानियस्य उपजायते प्रसन्यते तस्य हि आशु बुद्धिः परि अवतिष्ठते न अस्ति बुद्धिः युक्तो न च अयुक्तस्य भावना न च अभावत शान्तिः असतं स कुतः सुखम् इन्द्रियाणां हि चरतं यत्मः अनुविधीयते तस्य अस्य हरति प्रज्ञं वायुनवम् इव अम्बसि तस्मात् महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता यानि स सर्वभूतानां तस्यं जगति संयमि यस्य जाग्रति भूतानि शानि स पश्यत् मुनः आपूर्यमाणम् अचलप्रतिष्ठं समुद्रम् अपहत प्रविशन्ति यद्दत् तद्दत् कामा यं प्रविशन्ति सर्वे स शान्तिम् अवाप्नोति न कामकामी विहाय कामान् इह सर्वान् पुमञ्चरति निष्क्रियः निर्मन्निरसहङ्कारः स शान्तिम् अधिगच्छति एषा ब्रह्मस्थितिः पार्थ न एनं प्राप्य विमुहति स्थित्वा अस्याम् अन्तकाले अपि ब्रह्म निर्मलम् इति श्रीमद्भगवद्गीता साङ्ख्ययोग नामक द्वितीयोऽध्याय श्लोक पठन् समाप्त हरे कृष्ण।